विनायकं भक्तावासं स्मरे नित्यम् आयुष्कामार्धसिद्धये प्रथमं वक्रतुण्डं च एकदं तं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं षष्टं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टकम् नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पटेन्नरः न च विघ्नभयं तस्या सर्वसिद्धिकरं परम् विद्याद्धि लभते विद्यां धनाद्दि लभते धनम् पुत्राद्धि लभते पुत्रान् मोक्षाद्धि लभते गतिम् जपेत् गणपतिस्तोत्रं षट्विर्मा सहि फलं लभेत् संवस्तरेण सिद्धिम चा लभते नात्र संशयः अष्टानाम ब्राह्मणानां च लिखित्वायेह समर्पयेत् तस्य विद्या भवे सर्वा गणेशस्य प्रसादतः इति श्री नारदपुराणे क्षुदुद्रखण्डानिनादाभिरामम् चलत्ताण्डवोद्धण्डवत्पद्मतालम् लसत्तुन्दिलाङ्गोपरिव्यालहारम् गणाधीशमीश्यानसूनुमीडे

प्रकाशिजपारक्तरप्रसूना प्रवालप्रभातारुणज्योतिरेकम् प्रलम्बोदरं वक्रतुण्डैकदन्तम् गणाधीशमीशूनुं तमीडे विचित्र स्फुरद्रत्नमाला किरीटम् किरीटो विभूषम् विभूषैकभूषं भवध्वं सहेतुं गणाधीशमीशोनुं कमीडे दं च धुजा वल्लरीदृश्यमूलो उच्चलभ्रूलताविभ्रमभ्राजदक्षम् मरुत्सुन्दरी चामरयिष्येव्यमानम् गणाधीश्यमी तमे पुरन्निष्ठुरालोलपिङ्गाक्षितारम् कृपाकोमलोदारलीलावतारम् कलाबिन्दुगं गीयते योगिवत्यै गणाधीशमीशोनुं तमीडे यमेकाक्षरं निर्मलं निर्विकल्पं। गुणातीतमानं दमाकारशून्यम् परं पारमोङ्कारमाम्नाय गर्भम् वदन्ति प्रगल्भं पुराणं तबीडे चिदानन्दसान्द्राय शान्ताय तुभ्यम् नमो विश्वकर्ते च हर्ते च तुभ्यम् नमोऽनन्तलीलाय कैवल्यभासे नमो विश्वबीज प्रसीदेशे सूनो इमं सुस्तवं तरुत्थाय भक्त्या पठेद्यस्तु मर्त्यो लभेत् सर्वकामान् गणेशप्रसादेन सिध्यन्दिवाचो गणेशे विभो दुर्लभं किं प्रसन्ने इति श्रीमत्शङ्कराचार्यकृत श्रीगणेशुजम् श्रीगणेशभुजम् श्रीगणेशभुजङ्गम्